व्याख्या मुद्राक्षमाला कलशसुलिखितैः राजदम्भोजपानिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णं मूकेभ्योऽप्यार्द्रचित्ता दिशति करुणया याजवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा। श्री गुरुभ्यो नमः। नमस्सभाये भारतीय ज्ञान परंपरा विषये एकदिनव्यापिन्यां राष्ट्रीय कार्यशालायां मान्याः परिसर निदेशकवर्याः आचार्याः सुब्राय भट्टवीवर्याः अस्माकम् आह्वानमुररीकृत्य चाणक्य विश्वविद्यालयस्य सहाचार्यः श्रीमान् डॉक्टर नवीन भट्टवर्यः अस्याः कार्यशालायाः मुख्यसंयोजकाः महान्तः शाब्दिकाः आचार्याः अनंत कृष्णानंत पद्मनाभवर्याः अन्ये प्राध्यापकाः छात्राश्च वयमत्र समवेताः। यथा संप्रदायम् आदौ वैदिक मंगलाचरणं करोति आयुष्मान् श्रीवत्साङ्कः। हरिः ओम। प्रजापतेराप्त्यै श्यामा एकरूपा भवन्ति एवमिव हि प्रजापतिः समृद्ध्यै तान् पर्यज्ञिकृतानुत्सृजति मरुतो यज्ञमजिघागुंसन् प्रजापतेः तेभ्य एतां मारुतीं वशामालभत तयैवैनानशमयत् मारुत्या प्रचर्य एतान् संज्ञपयेत् मरुत एव शमयित्वा एतैः प्रचरति यज्ञस्याघाताय एकधा वपाजुहोति एकदेवत्या हि एते अथो एकधैव यजमाने वीर्यं दधाति नैवारेण सप्तदश शरावेनैतर्हि प्रचरति एतत्पुरोडाशाह्येते अथो पशूनामेव छिद्रमपि दधाति सारस्वत्योत्तमया प्रचरति वाग्वी सरस्वती तस्मात् प्राणानां वागुत्तमा अथो प्रजापतावेव यज्ञं प्रतिष्ठापयति प्रजापतिर्हि वाक् अपन्नदति भवति तस्मान्मनुष्याः सर्वां वाचं वदन्ति। हरिः ओम। वैदिक मंगलम आचरितवते वेदज्ञाय आयुष्मते श्रीवत्साङ्काय साधुवादाः सम्प्रति लौकिक मंगलम आचरति आयुष्मान् श्रीवत्सः। गजाननयुतं गणेश्वरं गजाननयुतं गणेश्वरं श्रीगजाननयुतं गणेश्वरं श्री भजामि सततं सुरेश्वरं श्रीगजाननयुतं गणेश्वरम् अजेन्द्र पूजित
विघ्नेश्वरम् अजेन्द्रपूजित विघ्नेश्वरम् अजेन्द्रपूजित विघ्नेश्वरं गणादिसन्नुतपदपद्मयुगं कुञ्जरभञ्जन चतुरतरगरम् कुञ्जरभञ्जन चतुरतरगरं गुरुगुहादिनुत प्रणवाकारं गजाननयुतं गणेश्वरं श्रीभजामि सततं सूरेश्वरं श्री गजाननयुतं गणेश्वरं गणेश्वरं गणेश्वरम् लौकिकमङ्गलम् आचरितवते आयुष्मते श्रीवत्साय साधुवादाः सम्प्रति आचार्यान् परिसरनिदेशकान् सुब्रायभट्टवर्यान् नवीनभट्टवर्यं मुख्यसंयोजकान् कृष्णानन्तपद्मनाभवर्यांश्च सम्प्रार्थये यत् दीपप्रज्वालनपुरस्सरम् अस्याः कार्यशालायाः उद्घाटनं कुर्वन्तु इति। उद्दीप्यस्वजातवेदो वघ्नन्निर्वृतिं मम पशुभिश्च मह्यमावह जीवनं च दिशो दिशा। अस्याः कार्यशालायाः विशिष्टवक्तुः नवीनभट्टवर्यस्य परिचयपुरस्सरं सर्वेषां स्वागतं व्याहरन्ति। अस्याः कार्यशालायाः मुख्यसंयोजकाः आचार्याः कृष्णानन्तपद्मनाभवर्याः। निदेशकमहोदयम् एवं अन्यांश्च अध्यापकान् अभिवन्द्य अत्र भारतीयज्ञानपरम्परायाः सम्बद्धतया संस्कृतक्षेत्रस्य सम्बन्धः कथं भवितुमर्हति, तत्र संस्कृतक्षेत्रं भारतीयज्ञानपरम्परया कथं सम्बद्धं भवति इति विषये
मान्याः कुलपतयः आचार्य श्रीनिवास वर्खेडी महोदयाः सर्वत्र परिसरेषु एतादृशं कार्यं प्रचलतु येन अध्यापकाः छात्राश्च सम्यक् प्रबुद्धाः भवन्तु एतस्मिन् विषये IKS इति विषये सर्वेषाम् अस्माकं ज्ञानं संवर्धताम् इति आशयेन तैः एवम् आज्ञा कृता। तदनुरोधेन अत्र इदं कार्यं प्रचलति इति आदौ तेभ्यः कुलपतिमहोदयेभ्यः अपि मनसा अत्र स्वागतं वयं वचसा व्याहरामः। तदनु अस्मिन् कर्मणि अस्मान् कार्यदिशि प्रचोदयन्तः वर्तन्ते आचार्याः सुब्रायभट्टमहोदयाः निदेशकाः। ते अत्र अस्मिन् कर्मणि यद्यद् योग्यं भवति तत्सर्वं सम्यक् क्रियताम् इति चोदनया अस्मान् उपाकुर्वन्, एवञ्च अत्र इदानीम् अध्यक्षस्थानम् अलङ्कृतवन्तः अपि वर्तन्ते आचार्याः सुब्रायभट्टमहोदयाः। तेषां स्वागतं व्याहरामः। अहं बालाजीमहोदयान् निवेदये पुष्पगुच्छ प्रदानेन तेषां कृते स्वागतं व्याहरन्तु इति। एवमेव अत्र समागताः वर्तन्ते नवीनभट्टमहोदयाः, चाणक्यविश्वविद्यालये सहाचार्याः वर्तन्ते। तत्र प्रायेण वयं सर्वेपि परिचिन्मः तान्। तथा कोऽपि परिचयः नास्ति इति छात्रः अस्ति चेत् तस्मै किञ्चित् परिचयः देयः इत्युद्देश्येनैव अत्र परिचयः इति उच्यते। चाणक्यविश्वविद्यालये आचार्यैः कार्यं क्रियमाणं वर्तते। अत्रैव अध्ययनं कृतं। शृङ्गगिरिपरिसरे एव पूर्वम् अध्ययनं कृतं वर्तते। तेषाम् अध्ययनसमये एव विदेशे अमेरिका संस्थया कन्नडभाषा संस्थया काचित् प्रतियोगिता कृता। तत्र विशिष्टः पुरस्कारः आचार्यैः अध्ययनसमये एव तदानीं प्राप्तः वर्तते। अहं स्मरामि। एवं शास्त्रे भूयान् परिश्रमः अपि कृतः। कृतभूरिपरिश्रमाः आचार्याः वर्तन्ते। एवं भारतीयज्ञानपरम्परायाम् इदानीं चाणक्यविश्वविद्यालये तैः कार्यं क्रियते इति उच्यते। सामान्यतः तस्य अध्ययनसमये, तेषाम् अध्ययनसमये अस्माभिः एवं चिन्त्यते, अयं कश्चित् चाणक्यः, नाम किञ्चित् विलक्षणबुद्धिमान् इति अनुभवः अस्माभिः अनुभूयते स्म। यतः तस्य मध्ये मध्ये एकवचनम् आगच्छदस्ति, क्षम्यताम्। एवं तस्य अध्ययनसमयेपि एवं तथाविधाः प्रश्नाः भवन्ति स्म। यत् अस्माभिरपि किञ्चित् चिन्तनं कर्तव्यम्। झटिति यथा समाधातुं न शक्यते तथा एवं प्रश्नाः भवन्ति स्म। एवं इदानीम् IKS विषयेपि कृतभूरिपरिश्रमाः वर्तन्ते। पूर्वम् अम्मा इति केरळदेशे प्रसिद्धा अमृता विश्वविद्यालयस्य संस्थापिका वर्तते। तत्र तस्मिन् विश्वविद्यालये कार्यम् अकारषीत्। सम्प्रति चाणक्यविश्वविद्यालये क्रियते। एवं IKS विषये अत्यन्तं प्रबुद्धं पाण्डित्यं तेषु वर्तते। नाम विद्यमानस्य ज्ञानस्य कथम् अन्वयः इत्यत्र
महती प्रज्ञा वर्तते तेषाम्, अतः तेषां कृते हार्दं स्वागतं व्याहरामः। अहं निदेशकान् सम्प्रार्थये पुष्पगुच्छप्रदानेन हार्दं स्वागतं व्याहरन्तु इति। एवम् अस्य कार्यक्रमस्य का उपयोगिता? इत्यत्र बहवः प्रकाराः वर्तन्ते। लिङ्ग्विस्टिक् अप्लेन्स् इति तत् कथं भवितुमर्हति IKS इत्यनेन सह इति, एवं विज्ञानक्षेत्रेण सह सम्बन्धः कथं भवितुमर्हति, एवम् शास्त्रैः सह अपि कथं सम्बन्धः भवति इति। यतः ज्ञानमपि अस्ति, लोकः स्वीकृता लोकः अपि अस्ति, किन्तु तयोः कश्चन सेतुः अपेक्ष्यते। अतः तस्यां दिशि एतत् भारतीयज्ञानपरम्परा इति या संस्था वर्तते, परम्परा इत्यत्र परं प्रुणाति पिपूर्ति इति वा, परम्परा इति श्रेष्ठतां पूरयति, पालयति, परं श्रेष्ठम् इति। अतः यद् ज्ञानं परं वर्तते तत् पालयति। It means the transmission of knowledge from one generation to another generation. अतः तत्र एवं परम्परा इति यद्वर्तते, भारतीयज्ञानपरम्परा, तस्यां दिशि काचित् संस्था अपि संस्थापिता वर्तते, यया संस्थया सर्वविश्वविद्यालयाः योजिताः वर्तन्ते, तदनुगुणं कार्यं कर्तव्यम् इति। एवं एका प्रथा अपि वर्तते, परम्परा इत्युक्ते freezing the thought at one state and flowing in the same way इत्यपि केचन वदन्ति। नाम यद् ज्ञानं तदा आसीत्, it has been freezed and flowing in the same condition। नाम आक्षेपं कुर्वन्ति एवं केचन एतत् परम्परा इत्युक्ते एवम् आक्षेपं कुर्वन्ति। परम्परा इत्युक्ते किम् इत्युक्ते, if you define as that भारतीयज्ञानपरम्परा इत्युक्ते किञ्चित् ज्ञानं तदा a flash of thought यत् प्राप्तं वर्तते, it has been freezed and it has been flowing in the same way. So I do request to address this also, Mr. Naveen. So एवं परम्परा इत्युक्ते इदमेव वा, frozen thought, अथवा is there any liveliness in the present day society? अतः तत्र विषयेपि किञ्चिदिव विश्लेषणम् अस्माकम् अपेक्ष्यते। एवं तस्यां दिशि आचार्याः बहु अस्मान् बोधयन्ति, तेषां कृते हार्दं स्वागतं व्याहृतं वर्तते, पुनः पुनः अपि स्वागतं व्याह्रियमाणं वर्तते। एवम् अध्यापकाः अत्र सम्प्रार्थिताः आगत्य एतत् ज्ञानं वयं सर्वेपि प्राप्नुमः इति। एवञ्च अत्र उपस्थिताः ये अध्यापकाः वर्तन्ते, एवं सहनिदेशकाः अपि आगताः, तेषां कृतेपि स्वागतं व्याह्रियते, अध्यापकेभ्यः स्वागतम्। एवं यदर्थम् अयं कार्यक्रमः आयोजितः वर्तते, कुलपतीनां निर्देशपत्रेपि वर्तते, आदेशपत्रेपि छात्राः सम्यक् प्रबोधनीयाः इति। एवम् अग्रेपि एतत् इंटराक्टिव् सेशन् इत्यपि वर्तते। अतः भवतां याः जिज्ञासाः वर्तन्ते ताः जिज्ञासाः अत्र सम्यक् प्रकटयन्तु, एवं ज्ञानं प्राप्नुवन्तु, येन च ज्ञानेन अग्रे भवन्तः अस्यां दिशि कार्यं कर्तुं शक्नुयुः इति। एवञ्च अत्र तदर्थम् उपस्थितानां छात्राणां कृतेपि हार्दं स्वागतं व्याह्रियते। एवं अत्र
अस्मिन् कर्मणि बहवः परोक्षरूपेणापि साहाय्यं कुर्वाणाः वर्तन्ते. तेभ्यः सर्वेभ्यः अपि हार्दं स्वागतं व्याहृत्य अहं मत्कर्मणः विरमामि. धन्यवादाः. अल्पे काले समागतस्य नवीनभट्टवर्यस्य महान्तं परिचयं कृत्वा सर्वेषां स्वागतं व्याहृतवद्भ्यः अस्याः कार्यशालायाः मुख्यसंयोजकेभ्यः कृष्णानन्तपद्मनाभवर्येभ्यश्च स्वागतं व्याहरामः. तदर्थम् अत्र बालाजीमहोदयान् प्रार्थयेतु पुष्पगुच्छं दत्वा. आधुनिक विद्या व्यवस्थायां भारतीय ज्ञान परंपरा विभागः 2020तमे वर्षे अक्टोबर् मासे आरब्धः. अयं विभागः भारत सर्वकार शिक्षा मंत्रालयस्य अधीने वर्तते. तत्रापि अयं विभागः AICTE अखिल भारत तार्किक सांकेतिक शिक्षा परिषत् इत्यस्य कार्यालये नवदेहल्यां स्थापितः. अस्य मुख्य उद्देश्यं तावत् राष्ट्रीय शिक्षा नीतिः NEP 2020 नूतन शिक्षा नीत्यनुसारं प्राचीन भारतीय विज्ञानस्य आधुनिक शिक्षया सह समन्वयः अस्य मुख्यं लक्ष्यम्. एवं भारत सर्वकार शिक्षा मंत्रालयेन प्रकल्पिते नवीने उपक्रमे नवीने वत्सरे नवीन कार्यशालायामस्यां सदा सर्वास्वस्थासु नवीनः सर्वदा हसन्मुखः महान् शाब्दिकश्च चाणक्य विश्वविद्यालयस्य ज्ञानपरम्परा विभागे शोभमानः सहाचार्यः नवीनभट्टः अस्मान् भारतीय ज्ञानपरम्परा विषये उद्बोधयितुं समायातः. भवतां सर्वेषां कृते नवीनभट्टवर्यः आदर्शः वर्तते. युवा विद्वान्. अनन्तपद्मनाभवर्यः उक्तं परिचयसन्दर्भे वस्तुतः प्रथमं यदा अहम् आगतवान् 12-2000तमे वर्षे वस्तुतः कक्षायां तेन सहैव मम कश्चन विशिष्टः सम्बन्धः प्रथमवारं. तादृशः अध्यापकाः अपि वक्तुं न शक्नुवन्ति. तादृशान् प्रश्नान् पृच्छन्ति. पद्मनाभवर्यैः उक्तं तथा भवन्तोपि तथा तं नवीनभट्टवर्यं दृष्ट्वा प्रेरिताः भवेयुः इति धिया अयं समाहूतः महद्भाग्यं वर्तते. अतः नवीनभट्टदोषज्ञं ज्ञानसिन्धुं सुबोधकं भारतीय परंपरा रक्षकं विबुधोत्तमम् आधुनिक विज्ञानस्य प्राचीनमतसंगमं वक्तारञ्च प्रवीणञ्च नवीनं विदुषां वरं तादृशं नवीनभट्टवर्यम् आह्वयामि सर्वांश्च उद्बोधयितुम्. किरन्ति मंगलस्मेरैः कटाक्षैः करुणामृतं समये सन्निधत्तान्मे सूक्तिधेनुः सरस्वती. सभायै नमः. मद्गुरुभ्यः समेभ्यः मित्रेभ्यश्च. अत्र अधुना अध्यापकाः सन्ति मित्राणि. तान् सर्वानपि
अभिवन्द्य छात्रानेव उद्दिश्य केचन विचाराः वक्तव्याः इति चिन्तितवान् अस्मि। परिचयकाले तदुत्तरकाले च मद्विषये यद्यद्वा उक्तं तत्सर्वं महताम् एकः गुणः अस्ति, परगुणपरमाणून् पर्वतीकृत्य नित्यम् इति। अहं तु सर्वदा अस्याः परम्परायाः छात्रः एव। तत्र विबुधत्वं चिन्त्यम्। भारतीयपरम्परा केन्द्रम् इति अस्मत् किञ्चित् केन्द्रमस्ति विश्वविद्यालये चाणक्ये। तत्राहं गतेभ्यो 10 वर्षेभ्यः अन्यत्रापि आसं कर्म कुर्वन् अस्मि। अयं विचारः नूतनः यद्यपि भाति, IKS इति इण्डियन् नालेज् सिस्टम्स् अथवा भारतीयज्ञानपरम्परा इति, परम् अयं विचारः अनेन केन्द्रेण अनेन परिसरेण सर्वदा अनुसृतः एव। नाम भारतीयज्ञानपरम्परा इति किञ्चित् अन्यत् वस्तु नास्ति। ये ये विचाराः भारते वर्तन्ते च ते सर्वेपि विचाराः एकस्य छत्रस्य अधः अधुना स्थापिताः IKS इति। तद्व्याकरणं वा भवतु अत्र अथवा अत्र पाठ्यमानाः येपि विचाराः भवन्तु, ते सर्वेपि IKS इति बृहन्नाम्ना अधुना कथिताः भवन्ति। पूर्वं चेत् व्याकरणं, मीमांसा इति शास्त्रस्यैकस्य नाम अस्माभिः उच्यते स्म। अधुना तत्र भारतसम्बद्धाः 100 विचाराः सन्ति। शिल्पशास्त्रम् अस्ति, आर्किटेक्चर्, इण्डियन् टेम्पल् आर्किटेक्चर् अस्ति, टेम्पल् मैनेज्मेण्ट् अस्ति, अथवा ग्रामीणपरिसरे विद्यमाना काचित् आर्थिकी व्यवस्था वर्तते। सापि चिन्त्या एतदर्थम् अकाडेमिक्स् मध्ये अथवा यत् कथ्यते मेन् स्ट्रीम् अकाडेमिक्स् दट् यूजुवली हैपन्स् इन् यूनिवर्सिटी और सपोज्ड टू बी हैपनिंग इन द यूनिवर्सिटी सेटअप, देयर शुड बी अ प्रोविजन टू डिस्कस अबाउट दीस् थिंग्स। अन्यथा कथं भारतीय ग्रामीण परिसरे विद्यमाना आर्थिकी व्यवस्था इत्येतस्य विषये विश्वविद्यालये कथं वा अध्ययनं भवति अथवा चर्चा भवति। एतत् चर्चा करणाय एतत् कॉइन कृतमस्ति IKS इति। वस्तुतः भारते एतत् कथ्यते इण्डियन् नालेज् सिस्टम्स् इति। अस्य प्राक्तनः उपयोगः आफ्रिका खण्डे आसीत्। They were also once upon a time colonized by British, but they thought of reviving their tradition. Africans, think about them. They are not much empowered in terms of economy, but still they thought of reviving their cultural traditions through indigenous knowledge system. They called it IKS. Param 2002 मध्ये प्रोफेसर कपिल कपूर, यू मस्ट हैव हर्ड ऑफ हिम, सः पूर्वं JNU मध्ये कर्म करोति स्म। अधुना वयसा वृद्धः, ज्ञानेन तु युवा। कदाचित् ऑनलाइन माध्यमेन तेन सह अपि सम्भाषणम् अत्र भवतु इति अहं कामये। सः स्वकीये पुस्तके इंडियन नॉलेज सिस्टम अथवा IKS इति पदजालं निर्मितवान्। तस्यैव उपयोगः 2020 मध्ये यदा भारतं कोरोना इत्यनेन दुष्कालेन गच्छति स्म, तत्काले 2020 NEP 2020 आगतं। तत्र बहुधा इमे विचाराः तत्र क्रोडीकृताः। सर्वोपि विचारः IKS तेन सम्बद्धो भवतु इति NEP इत्यस्य आशा वर्तते। तत्र IKS इति मेन् स्ट्रीम् मध्ये भारते आनीतं वर्तते। तस्यैव विचारः सर्वत्र प्रवर्तते। यथा उक्तं पूर्वमत्र मिनिस्ट्री ऑफ एजुकेशन इत्यनेन तदर्थमेव एकः पक्षः निर्मितः, विंग, दे कॉल इट एज IKS wing. Of course they were operating from AICTE earlier, but now they have a separate wing for that, and they are funded in good terms. So that because of that funding only, all these workshops are happening across India, across universities, not only traditional universities like ours, I mean of CSU, but there are universities which are earlier were not connected at all towards these thoughts. Let us say, okay, I don't want to take the names. So such universities also now are conducting this kind of workshops. So we are gathered here, and throughout the day perhaps we'll try to share some more thoughts on these lines. With that, I conclude my speech for this inaugural session. Dhanyavadah. अस्मिन् उद्घाटनसत्रे भारतीयज्ञानपरम्परायाः उद्देशं, कथं देशे कथं कार्यशालाः प्रचलन्ति इत्यस्मिन् विषये किञ्चिदेव अधुना उक्तं महोदयेन। तथापि सायङ्कालं यावत् सत्राणि सन्त्येव,
तत्र सर्वैः छात्रैः सह संवादः भविष्यति। बहून् विषयान् इतोपि अग्रे नवीनभट्टवर्यः कथयिष्यति, वयं श्रोष्यामः। अतः सान्दर्भिकधन्यवादान् समर्पयामि नवीनभट्टवर्याय। साम्प्रतं परिसरनिदेशकवर्यान् अनुमोदयेत् अध्यक्षभाषणेन अस्मान् सन्तोषयन्तु इति। श्रीगुरुभ्यो नमः। समस्तभाभ्यः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अयि मान्याः, अस्माकं अद्यतन कार्यशालायाः वक्तृत्वेन अस्माकम् आह्वानम् अङ्गीकृत्य अत्र विशेषज्ञरूपेण अत्र समागताः अस्माकं परिसरस्य प्राक्तनछात्राः एवं चाणक्य विश्वविद्यालये उपाचार्यपदे विराजमानाः डॉक्टर नवीन भट्ट गंगोत्री महोदयाः एवं अस्माकं परिसरस्य सहायक निदेशकाः आचार्याः विद्वांसः आर् बालाजीवर्याः, अस्य कार्यक्रमस्य संयोजकाः विद्वांसः आचार्याः पद्मनाभं वर्याः एवं अत्र संगणक विभागीय व्यवस्थापकाः सर्वे च सर्वाश्च गुरुस्थानीयाः तथैव अस्यां कार्यशालायां भागग्राहिणः सर्वे च सर्वाश्च छात्राः। इदानीं यद्वक्तव्यं तत् एतैः उक्तम् एवम् अग्रे च कार्यशालायां विमर्शः क्रियते, किन्तु इदं किञ्चित् अस्माभिः अवधेयमस्ति। तत्र भारतीयज्ञानपरम्परा इति IKS इंडियन नॉलेज सिस्टम इति एकः विभागः भारतसर्वकारेण शिक्षामन्त्रालय द्वारा HRD द्वारा निर्मितः इत्युक्तौ संयोजितः। तस्य विभागस्य UGC मान्यता प्राप्ता। अतः सर्वत्रापि विश्वविद्यालयेषु तस्याः संस्थायाः अथवा विभागस्य एकैकं केन्द्रम् आरब्धमस्ति शाखारूपेण। तद्वारा भारतीयज्ञानपरम्परायाः परिचयः विकासश्च भवेत् इति भारतसर्वकारस्य आशयः। तदर्थं महान् धनराशिविशेषोऽपि सर्वकारेण प्रदत्तः। तस्य विनियोगः अस्माभिः वास्तविकरूपेण विनियोगः कथं कर्तव्यः इत्येव अस्माकं इदानीं चिन्ता अस्ति। तादृशं धनं तत्र प्रभूतं धनं दत्तमस्ति, किन्तु तस्य सद्विनियोगः भवेत्, केन मार्गेण तस्य विनियोगः भवेत् इत्यपि चिन्तनं प्रवर्तते। UGC स्तरे तादृशधनराशिविशेषः वर्तते। एवम् अत्र पूर्वं कश्चन कालः आसीत्, अस्माकं अध्ययनं किमर्थम् इत्युक्तौ सर्टिफिकेट् प्रमाणपत्रप्राप्त्यर्थं, प्रमाणपत्रं तु उद्योगप्राप्त्यर्थं, उद्योगः जीविकार्थः इति एका भारतीयज्ञानपरम्परा इति वत् एका परम्परा आसीत्। इदानीमपि प्रवर्तते क्वचित्। मया गतसप्ताहे इयं परम्परा श्रुता अस्ति। यतः
सान्दर्भिकरूपेण इदं वक्तव्यमस्ति भवतां भवद्भिरपि अवगन्तव्यमस्ति। अस्माकं तु अत्र परीक्षार्थम् अस्माकम् अवकाशः नास्ति, अस्माकं तु केवलं पत्रम् अपेक्षितम् इति। तर्हि किमर्थं कक्षायाम् आगम्यते इत्युक्तौ अटेण्डेन्स् कृते इति प्रामाणिक उत्तरं प्राप्तं। किन्तु इयं स्थितिः इदानीं नास्ति। इदानीं तु अध्ययनं किमर्थम् इति ज्ञानप्राप्त्यर्थं। ज्ञानं तु उद्योगप्राप्त्यर्थं वा भवतु अथवा धनसम्पादनार्थं वा भवतु प्रामाणिकरूपेण व्यवस्थार्थं सिद्धं। केवलं प्रमाणपत्रप्राप्तिमात्रेण अद्य उद्योगप्राप्तिर्वा अथवा बहिः अवकाशो वा न लभ्यते इति तु 100% सत्यम् अद्यतनकाले। अतः इयं कार्यशाला आयोजिता अस्ति। यतः भारतीयज्ञानपरम्परा इत्युक्तौ समुद्रसदृशा वर्तते। तत्र किमपि अस्माभिः वक्तव्यं किमपि नास्ति। किन्तु तत्र कति अवकाशाः सन्ति, कथम् अस्माभिः चिन्तनं कर्तव्यम् इति अद्यतन कम्प्यूटर् युगे अस्माभिः बहुधा चिन्तनं कर्तव्यमस्ति। तदर्थं यथा NEP 2020 इति अस्ति, तत्रापि तत्र विशेषरूपेण एतादृशविषये अवकाशः विशेषरूपेण प्रदत्तः। अतः तस्य चिन्तनम् अधिकं भवेत् इति। तदर्थं यथा इदानीम् आचार्यकक्षासमनन्तरं कुर्वन्ति अथवा अग्रे उद्योगं कुर्वन्ति चेदपि उद्योगं कुर्वन्तः अपि एतादृश NEP द्वारा तत्र प्रोजेक्ट् स्वीकर्तुं शक्नुवन्ति। एतादृश कथम् अयं विचारः कर्तव्यः, कथम् अयं मार्गः इति मार्गदर्शनं तत्र अस्यां कार्यशालायां भविष्यति। कथं स्वतन्त्ररूपेण एतादृश प्रोजेक्ट् स्वीकृत्य अस्माभिः कार्यं कर्तुं शक्यते। तेन अर्थात् ज्ञानप्राप्तिरपि भवति, धनप्राप्तिरपि भवति इति एतद्द्वयमपि अर्थात् सिद्ध्यति। एकं प्रधानम्, अपरं तु आर्थिकम् अर्थात् सिद्ध्यति। यदि धनप्राप्तिः यदि प्रधानम् अङ्गीक्रियते, ज्ञानप्राप्तिः अर्थात् सिद्ध्यति। यदि ज्ञानप्राप्तिः इति प्रधानम् अङ्गीक्रियते, धनप्राप्तिरपि अर्थात् सिद्ध्यति। अतः एतद्द्वयमपि अनेन सिद्ध्यति इति कृत्वा तत् NEP द्वारा, न्यू एजुकेशन् सिस्टम् द्वारा अयं कथं निर्वाहः कर्तव्यः इति अद्य इयं कार्यशाला आयोजिता। तदर्थम् इदानीं स्थापकैः पद्मनाभं वर्यैः उक्तम्, अयं नवीनभट्टवर्यः अस्माकम् आह्वानम् अङ्गीकृत्य अत्र समागतः। भवद्भिः इदानीं श्रुतः, अयं नवीनभट्टवर्यः अध्ययनकाले एव सः प्रतिभावान् अस्ति। यतः भवन्तः जानन्ति डालर् रूपेण सः अध्ययनकाले एव प्रैज़् स्वीकृतवान्। अतः अयं विशेषः वर्तते। अस्माभिरपि एतादृशविषये अस्माभिरपि किञ्चित् कर्तव्यम्। अस्माकम् आत्मविश्वासः यथा भवेत् तथा अस्माभिः अग्रे कर्तव्यम् अस्ति। एते उद्बोधनं कुर्वन्ति। अतः इदानीम् इयं कार्यशाला उद्घाटिता अस्ति। अयं चाणक्य विश्वविद्यालये बेङ्गलूरुनगरस्थे अयं विशेषरूपेण एतादृश NEP द्वारा यत् प्रोजेक्ट् भवति तत्रापि यत् केन्द्रमस्ति तत्र विशेषरूपेण अयं कार्यं कुर्वन् अस्ति। तस्य आमूलाग्रपरिचयः अस्य अस्ति नवीनभट्टवर्यस्य। अतः स एव अत्र उद्बोधनं कर्तुं समर्थः इति अस्माभिः चिन्तितं। तदर्थं सः आहूतः। एवम् अस्माकम् आह्वानम् अङ्गीकृत्य अत्र अयं नवीनभट्टवर्यः आगतवान् अस्ति। अग्रे उद्बोधनं करिष्यति। एवं मध्याह्नसत्रे भवतामपि यत् सन्देहः वर्तते वा विमर्शः वर्तते तमपि सः क्रियते। एवं सः उद्बोधनम् अपि करोति, मार्गदर्शनमपि करोति। अग्रे कदाचित् यदि प्रोजेक्ट् स्वीकर्तव्यमस्ति आचार्यसमनन्तरम् अथवा ये PhD छात्राः सन्ति तैरपि यदि अस्मिन् मार्गे कथं गन्तव्यम् इति चिन्त्यते मार्गदर्शनं तेभ्यः अहम् अत्यन्तं ससन्तोषं व्यक्तिगत परिसरतश्च स्वागतं व्याहरामि। एवं सर्वे च भागग्राहिणः समागताः सन्ति। ते सम्यक् अवबोधनं प्राप्नुवन्ति
दृढं विश्वसिमि अहं विरमामि। दृष्टिं न स्थापयन्ति। एकदा बेङ्गलूरुनगरे नवीन भट्टवर्येण कथितं यत् वयं विज्ञप्तिं दद्मः, कोऽपि नावेदयति, कोऽपि नागच्छति, अस्माकं निकटे बह्व्यः परियोजनाः वर्तन्ते इति। वस्तुतः एता परियोजनाकार्यं यदि भवन्तः कुर्वन्ति चेत् द्विविधम् अर्थं प्राप्नुवन्ति। अर्थः इत्युक्ते धनम्, अर्थः अर्थशब्दस्य प्रयोजनम् इत्यर्थः। अर्थो विधेयरैवस्तु प्रयोजननिवृत्तिषु। अतः एतादृशं सम्यक् उद्बोधनं भवद्भ्यः छात्रेभ्यः कृतवद्भ्यः आचार्येभ्यः निदेशकवर्येभ्यः नमो वाकपुरस्सरं धन्यवादान् समर्पयामि। एवम् अत्र उद्घाटनसत्रे अत्र अस्माकम् आह्वानं उररीकृत्य बहुदूरात् इत्युक्ते कल्याणपुरीतः बेङ्गलूरुनगरात् समागतः नवीनभट्टवर्यः इतः परम् अग्रिमसत्रेषु अस्मान् बहून् विषयान् उद्बोधयिष्यति। अस्मिन् उद्घाटनसत्रे उद्घाटनसत्रे वाङ्मुखं दत्तवते नवीनभट्टवर्याय अपि च मुख्यसंयोजकेभ्यः आचार्येभ्यः कृष्णानन्तपद्मनाभवर्येभ्यः अपि च अस्माकं परिसरस्य अत्र सहनिदेशकाः वर्तन्ते बालाजीमहोदयाः, अपि च मीमांसा विभाग समन्वयकाः आचार्याः सूर्यनारायणभट्टवर्याः, साहित्यविभागसमन्वयकाः आचार्याः राघवेन्द्रभट्टवर्याः, अन्ये प्राध्यापकाः, अस्याः कार्यशालायाः सदस्याः, छात्राः सर्वे अत्र समुपस्थिताः। अतः भवद्भ्यः सर्वेभ्यः धन्यवादान् समर्पयामि। अत्र अधुना पानीयव्यवस्था कल्पिता वर्तते। पानीयं स्वीकृत्य पुनः वयम् अत्र सम्मिलिताः स्मः। अत्र 11 वादने पुनः